व्याय च नमो वास्तव्याय च नमः वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः सङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रीवदाय च नमो दुरेवदाय च नमो हन्त्रे च हस्ताराय नमः सम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्ज्याय च वर्ज्याय च नमो प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः सस्प्याय च फेन्याय च नमः सिकत्याय च प्रवहत्याय च नमः किगुंशिलाय च क्षणाय च नमः कपर्दिने च नमः पुलस्ते च नमः हिरण्याय च प्रबध्याय च नमो व्रज्याय च गुष्याय च नमः स्तल्भ्याय च गेह्याय च नमो ऋजज्याय च निवेख्याय च नमः कात्याय च गौहरिष्ठाय च नमः शिष्याय च हरित्याय च नमः पागुंसभ्याय नमः चक्षुषे नमः लोक्याय च लभ्याय च नमः ऊर्ध्याय च सूर्याय च नमः प्राणाय च प्राणसदाय च नमो उद्गुरमाणाय च अभिनदे च अभिनदे च बृहदे च नमः एकोत्रिभ्यो धनस्वेभ्यश्च नमो वः किरीटेभ्यो देवानागुणदेभ्यो नमो नमो विचिन्वकेभ्यो नमो विच्छिन्नकेभ्यो नमः आनिर्हतेभ्यः द्रापे अन्नसस्पदे दलितनीललोहिता सम्प्रदानां मेघां वसूनां माभिर्मारुं मोचनां किञ्चनां ममन्ता इमा रुद्राय तवसे कपतिने क्षयधीराय प्रभरामहे मतिः यदा समसदे पदे चतुष्पदे विश्वां पुष्टङ्गसु नादुरं जाते भेषजि तया नो मृणदिवसे परिणो रुद्रसे हेतिर्गृणक्तो प्रत्येकसतो नमस्तीरामगवद्वा काय शिवो नः सुमना भव नमः आयुर्निधाय विद्मशान आचर पिनाकं विभृतागहि विपरिद्रविलोहित नमस्ते अस्तु भगवः यते सहस्राणि श्रीकण्ठादिवगुरुद्रा उपस्थिताः धर्माणि धर्मसि नीलग्रीवाः सिद्धिकण्ठाः सर्व अदः क्षमत्तरोदनेव धर्माणि धर्मसि देवि भूषशङ्करा नीलग्रीवा विलोहिता योधनेव धर्माणि धर्मसि ते नामधिपतयो विशिखा स कपर्दिनः देखागुंसश्रयोधनेव धर्माणि धर्मसि ते तथा जे पथां पतिरक्षय ऐलभेद आदिरुदितः देखागुंसश्रयोधनेव धर्माणि धर्मसि ते तीर्थानि प्रतरन्ति शिखासानि धन्यः देखागुंसश्रयोधनेव धर्माणि धर्मसि तिन्नेको विविदन्ते पात्रे कोऽपिबतो जनान् देखागुंसश्रयोधनेव धर्माणि धर्मसि च एतावन्तश्च भूयागुंसस्तदिशो रुद्रा विदस्तिरे देखागुंसश्रयोधनेव धर्माणि धर्मसि रुद्रेभ्यो देदिविजेखं मरिगमिगवः तेभ्यो दश प्रातिर्दश दक्षिणा दश प्रतीचिर्दशोदीचिर्दशोर्भाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो निर्णयन्तु ते जन्विग्मोजसनो दिष्टितमेघं मे दद्मः नमस्तु रुद्रेभ्यो जेन्तरिक्षे जेघं वादैकवः तेभ्यो दश प्रातिर्दश दक्षिणा।